ॐ शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सीदसाधनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितै यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। अधात पञ्चाङ्गरुद्राणां न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः। हरिः ॐ। ओङ्कारमन्तसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। या तैषः शिवतमा शिवं बभूवते धनुः शिवाशरव्याया तव तया नो रुद्रमृडया। ॐ नमो भगवते रुद्राय। नम ॐ पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ मं निधनपतये नमः। निधनपतान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। सर्वाय नमः। सर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत् सोमस्य सूर्यस्य सर्वलिङ्गग्स्थापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय। मम ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ शिं अपैतु मृत्युरमृतन्न आगन् वैवस्वतो नो अभयं कृणोतु पर्णं वनस्पतेरिवाभिनश्यतागुं रयः सचतान्नस्य श्रीपतिः। ॐ नमो भगवते रुद्राय। सिं ॐ पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ वां प्राणानां ग्रन्थिरसुरुद्रोमापि शान्तकः तेनान्नेनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय। वां ॐ उत्तराङ्गरुद्राय नमः। यत्र कुत्रस्थितं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ यं यो रुद्रो अग्नौ यो अप्सु यवोषधीश यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु।
ఓం నమో భగవతే రుద్రాయ. యం ఓం ఊర్ధ్వాంగరుద్రాయ నమః. ఓం భూర్భువస్సువః. ఓం నం తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్ర ప్రచోదయాతు. సంవర్తాగ్నతటిప్రదీప్తకనకప్రస్పద్ధితేజోమయం గంభీరధ్వనిసామవేదజనకం తామ్రాధరం సుందరం అద్దేन्दुद्दितिलोलपिङ्गलजटाभारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः. ఓం నమో భగవతే రుద్రాయ. నం ఓం పూర్వముఖాయ నమః. ఓం భూర్భువస్సువః. ఓం మం అఘోరేభ్యోదఘోరేభ్యో ఘోరఘోరతరేభ్యः సర్వేభ్యः సర్వసర్వేభ్యో నమస్తే అస్తు రుద్ధరూపేభ్యः. కాళాభ్రభ్రవరాञ्जनद्युतिनिवं यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणिप्रोद्घीर्णदंशाङ्कुरं सर्पप्रोतकपालसुक्तिसकलव्याकीर्णसच्छेखरं वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम्. ఓం నమో భగవతే రుద్రాయ. మం ఓం దక్షిణముఖాయ నమః. ఓం భూర్భువస్సువః. ఓం సిం సద్యో జాతం ప్రపద్యామి సద్యో జాతాయ వై నమో నమః. భవే భవేనాతి భవే భవస్వమాం భవోద్భవాయ నమః. ప్రాళేయాచలమిందుకుందధవలం గోక్షీరపేణప్రభం భస్మాభ్యక్తమనంగదహనజ్వాలావలీలోచనం బ్రహ్మేంద్రాధిమరుద్గణైస్తుతిపदैरभ्यच्युतं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम्. ఓం నమో భగవతే రుద్రాయ. సిం ఓం పశ్చిమముఖాయ నమః. ఓం భూర్భువస్సువః. ఓం వామదేవాయ నమో జ్యేష్ఠాయ నమః శ్రేష్ఠాయ నమో రుద్రాయ నమః కాలాయ నమః కలవికిరణాయ నమో బలవికిరణాయ నమో బలాయ నమో బలప్రమథనాయ నమః సర్వభూతధమనాయ నమో మనోన్మనాయ నమః. గౌరం కుంకుమపంకిలం సుతిలకం వ్యాపాండుగండస్థలం భ్రూవిక్షేపకటాక్షవీక్షణः సంసక్తకరుణోత్పలం స్నిగ్ధం బింబపలాధరం ప్రహసితం నీలాలకాలంకృతం వందే పూర్ణశశాంకమండలనిభం వక్త్రం హరస్యోత్తరం. ఓం నమో భగవతే రుద్రాయ. వాం ఓం ఉత్తరముఖాయ నమః. ఓం భూర్భువస్సువః. ఓం యం ఈశానः సర్వవిద్యానామీశ్వరः సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోధిపతిర్బ్రహ్మా శివో మే అస్తు సదాశివో. వ్యక్తావ్యక్తగుణేతరం పరతరం షట్త్రింశతత్వాత్మకం తస్మాదుత్తమతత్వమక్షరమితి ధ్యేయం సదా యోగిభిః. ఓంకారాదిసమస్తమంత్రజనకం సూక్ష్మాదిసూక్ష్మం పరం శాంతం పంచమమీశ్వరస్య వదనం కవ్యాపి తేజోమయం. ఓం నమో భగవతే రుద్రాయ. యం ఓం ఊర్ధ్వముఖాయ నమః. పూర్వే పశుపతిః పాతు దక్షిణే పాతు శంకరः పశ్చిమే పాతు విశ్వేశో నీలకంఠస్తదోత్తరే ఐశాన్యాం పాతు మాం శర్వాహ్యాగ్నేయాం పార్వతీపతిः నైరుత్యాం పాతు మాం రుద్రో వాయువ్యాన్నీలలోహితः ఊర్ధ్వేతి లోచనः పాతు అధరాయాం మహేశ్వరः ఏతాభ్యో దశదిగ్భ్యస్తు సర్వతః పాతు శంకరः నారుద్రో రుద్ధమర్చయేతు న్యాసపూర్వకం జపహోమార్చనాభిషేకవిధిం వ్యాఖ్యాస్యామః. या ते रुद्रशिवातनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिशाकसीः शिखायै नमः. अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधिं तेषाघुं सहस्रयोजने वदन्वानि तन्मसि शिरसे नमः. सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषाघुं सहस्रयोजने वदन्वानि तन्मसि ललाटाय नमः. आगुंसः सुशिषद्वसुरन्तरिक्षसद्दोता वेदिसदतिर्दुरो न सतु नुसद्वरसदृतसब्जो मसदब्जा गोजारुतजा अद्रिजारुतं बृहतु भ्रुवोर्मध्याय नमः. त्र्यम्बकैजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु नेत्राभ्या नमः. नमः श्रुत्याय च पथ्याय च नमः काट्याय च नेप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च कर्णाभ्या नमः. मानस्तोके तनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः
वीरान्मानो रुद्रभामितो वदीर्हविष्मन्तो नमसा विधेमते नासिकाभ्या नमः अवतत्यदनुस्त्वगुं सहस्राक्षशतेषुधे निशीर्यशल्याणां मुखा शिवो नः सुमना भवां मुखाय नमः नीलग्रीवासितिकण्ठाः सर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवासितिकण्ठादिवगुं रुद्रा उपसृताः तेषागुं सहस्रयोजने वदन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्त्वायुधाय नातताय दृष्णवे उभाभ्यामुतते नमो बाहुभ्यान्तवदन्वने बाहुभ्यान्नमः याते हेतिर्मीडष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा उपबाहुभ्यान्नमः परिनो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरगायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकायतनयाय मृडयां मणिबन्धाभ्यां नमः एतीर्धानि प्रचरन्ति सुकावन्तो निशङ्किनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि अस्ताभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः अंगुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो भलाय नमो भलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तज्जनेभ्यः नमः अघोरेभ्योदघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्धरूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्यां नमः नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतये उमापतये पशुपतये नमो नमः करतलकरपृष्ठाभ्यां नमः नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः कक्षाभ्यां नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमः पार्श्वाभ्यां नमः विद्युं धनुक्कपद्धिनो विशल्यो बाणवागुम् उत अनेशन्नस्येशव आभुरस्य निसङ्घतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातपतिरेक आसीत् सदाधारपृथिवीं ध्यामुते मां कस्मै देवाय हविषा विधेमां नाभ्यै नमः मेरुष्टमशिवतमशिवो नः सुमना भवां परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहीं खट्यै नमः ये भूतानामधिपतयो विशिखाशक्कपद्धिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि गुह्याय नमः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनानु तेषागुं सहस्रयोजने वदन्वानि तन्मसि अण्डाभ्यां नमः सचिरा जातवेदा अक्षरं परमं पदं वेदानागुं शिरवुत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवस्सु वरो अपानाय नमः मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वदे पितरं मोतमातरं प्रियामाणस्तनुवो रुद्ररीरिषः ऊरुभ्यां नमः एष ते रुद्रभागस्तञ्चुजस्वतेनावसेन परो मूजवतो ते ह्यवतत धन्वा पिनाकहस्तकृत्तिवासाः जानुभ्यां नमः सगुं सृष्टस्य सोमपा बाहुसिद्ध्योर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पति परिदीयारदेन रक्षोहा मित्रागुम् अपबाधमानः जङ्गाभ्यां नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतो सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु गुल्पाभ्यां नमः ये पदां पतिरक्षय ऐलवृदा युव्युतः तेषागुं सहस्रयोजने वधन्वानि तन्मसि पादाभ्यां नमः अध्यवोचदधिवक्ता प्रथमो दैव्यो विशको अहीगुश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः
कवचाय नमः। नमो भिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च उपकवचाय नमः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अतो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। नेत्रत्रयाय वौषटु प्रमुञ्च धन्वनस्त्वमुपयोरात्रियोर्ज्यां याश्च ते हस्तैषवपराता भगवो वपा अस्त्राय पटु यजेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि इति दिग्बन्धः। ओं नमो भगवते रुद्राये नमस्कारान्यसेतु। ओं मूर्ध्यै नमः। नं नासिकायै नमः। ओं ललाटाय नमः। भं मुखाय नमः। गं कण्ठाय नमः। वं हृदयाय नमः। तें दक्षिणहस्ताय नमः। रुं वामहस्ताय नमः। द्रां नाभ्यै नमः। यं पादाभ्यां नमः। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः। पादाभ्यां नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतधमनाय नमो मनोन्मनाय नमः। ऊरुभ्यां नमः। अघोरेभ्योदघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्धरूपेभ्यः। हृदयाय नमः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्धः प्रचोदयात्। मुखाय नमः। ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। मूर्ध्न्यै नमः। ओम अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रसादसिद्ध्यर्थे हंसगायत्री जपे विनियोगः। हंसाम् अङ्गुष्ठाभि नमः। हंसीं तर्जनीभ्यो नमः। हंसों मध्यमाभ्यो नमः। हंसैम् अनामिकाभ्यो नमः। हंसौं कनिष्ठिकाभ्यो नमः। हंसः करतलकरपृष्ठाभ्यां नमः। हंसां हृदयाय नमः। हंसीं शिरसे स्वाहा। हंसों शिखायै वषटु हंसैं कवचाय हुं। हंसौं नेत्रत्रयाय वौषटु हंसः अस्त्राय पटु। ॐ भूर्भुवस्सुवरोमिति दिग्बन्धः। गमागमस्तं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्तन्नमामि हंसं परमात्मरूपं। देहो देवालयप्रोक्तो जीवो देवः सनातनः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेतु। हंस हंसः परमहंसः सोऽहं हंसः सोऽहं हंसः। हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। हंस हंसेति यो ब्रूयादहंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा ततः सम्पुटमारभेत्। ॐ भूर्भुवस्सुवः। ॐ त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सोरमिन्द्रम् उवेणुचक्रं पुरोहोतमिन्द्रगुस्वस्ति नो मघवादात्विन्द्रः। ॐ नमो भगवते रुद्राय। ॐ पूर्वदिग्भागे इन्द्राय नमः। ॐ भूर्भुवस्सुवः। ॐ नं त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडोपयाजचेष्टाः यजिष्ठो वह्नितमस्सो शुचानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतो। ॐ नमो भगवते रुद्राय। नम ॐ आग्नेयदिग्भागे अग्नये नमः। ॐ भूर्भुवस्सुवः। ॐ सुगन्धः पन्तामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामाम्। ॐ नमो भगवते रुद्राय। ॐ दक्षिणदिग्भागे यमाय नमः। ॐ भूर्भुवस्सुवः। ॐ भं असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषी
अन्यमस्मदिच्च सातयित्या नमो देवि निरृते तुभ्यमस्तु ओं नमो भगवते रुद्राय भं ॐ निरृतिग्भागे निरृतये नमः ॐ भूर्भुवस्सुवः ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविद्भिः अहेडमानो वरुणेह बोद्धुरुसगुं समान आयुप्रमोषीः ओं नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं आनो नियुध्यस्यतिनेभिरध्वरं सहस्रणीभिरुपयाहि यज्ञं वायो अस्मिन् हविषि मातयस्व योऽयं पात स्वस्तिभिः सदा नः ओं नमो भगवते रुद्राय वं ॐ वायवदिग्भागे वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते वयगुं सोमौ व्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो असीमहि इन्द्राणी देवी सुभगा सुपत्नी ओं नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ रुं तमीश आनञ्जगतस्तस्तु सस्पतिं धियं जन्ममवसे होमये वयं पूषाणो यदा वेदसामसदृधे रक्षिता पायुरदब्धस्वस्तये ओं नमो भगवते रुद्राय रुं ॐ ईशानदिग्भागे ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्रां अस्मे रुद्रामेहना पर्वतासो वृत्रहत्ये बरहूतौ शजोषाः यः संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः ओं नमो भगवते रुद्राय द्रां ॐ ऊर्ध्वदिग्भागे आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं स्योना पृथिव्यववारुक्षरा निवेशनीं यच्चानश्चर्मसप्रदाः ओं नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पृथिव्यै नमः ओं भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सूरमिन्द्रं हुवेनुचक्रं पुरोहूतमिन्द्रग्स्वस्ति नो मघवादात्विन्द्रः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ओं नमो भगवते रुद्राय ॐ पूर्वदिग्भागे ललाटस्थाने इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाच चेष्टाः यजिष्ठो वह्नितमस्सो शुचानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मत् नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ओं नमो भगवते रुद्राय ॐ आग्नेयदिग्भागे नेत्रस्थाने अग्नये नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च सुगन्धः पन्तामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ओं नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे कर्णस्थाने यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च असुन्वन्तम यजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्च सातयित्या नमो देवि निरृते तुभ्यमस्तु नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ओं नमो भगवते रुद्राय भं ॐ निरृतदिग्भागे मुखस्थाने निरृतये नमः ॐ भूर्भुवस्सुवः ॐ गं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविद्भिः अहेडमानो वरुणेह बोद्धृसगुं समान आयुप्रमोषीः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ओं नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे बाहुस्थाने वरुणाय नमः
ॐ भूर्भुवस्सुवः ॐ वं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च आनो नियुध्यस्यतिनेभिरध्वरं सहस्रणेभिरुपयाहि यज्ञं वायो अस्मिन् हविषि मातयस्वां योऽयं पात स्वस्तिभिस्तदानः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय वं ॐ वायवदिग्भागे नासिकास्थाने वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च वयगुं सोमव्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहि इन्द्राणी देवी सुभगा सुपत्नी नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे जठरस्थाने कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ रुं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तमीश आनञ्जगतस्तस्तु षष्पतिं धियं जन्ममवसे हूमये वयं पूषाणो यदा वेदसामसद्धृधे रक्षिता पायुरदब्धस्वस्तये नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय रुं ॐ ईशानदिग्भागे नाभिस्थाने ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ ध्रां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रामेहना पर्वतासो वृत्रहत्ये बरहूतौ शजोषाः नमः यः संसते स्तुवते धाय वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय द्रां ॐ ऊर्ध्वदिग्भागे मूर्धस्थाने आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्योना पृथिवीभवानृक्षरा निवेशनीं यच्चानः शर्मसप्रदाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पादस्थाने पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ अं विभूरसि प्रवाहनो रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों शिखास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ आं वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों शिरसि स्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ इं स्वात्रोषि प्रसेता रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहिगुंसीः ॐ नमो भगवते रुद्राय इं ॐ भूर्भुवस्सुवरो मूर्ध्निस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ईं तुदोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ईं ॐ भूर्भुवस्सुवरो ललाटस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ उसिगसि कवि रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो नेत्रस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अङ्गारिरसि बम्बारी रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो कर्णस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ रुं अवस्युरसि तुवस्वान् रौद्रेणानीकेन पाहि मा आग्नेऽपि पुर्हि मा माहिगुंसीः ॐ नमो भगवते रुद्राय
ॐ भूर्भुवस्सुवरो मुखस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ॐ स्यन्द्यूरसिमार्जालीयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो कण्ठस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋं सम्राडसिकृशानु रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ऋं ॐ भूर्भुवस्सुवरो बाहुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋं परिषद्योऽशिवो मानो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो हृदयस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऐं पृथक्वासिनवस्वा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ऐं ॐ भूर्भुवस्सुवरो नाभिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऐं असंवृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ऐं ॐ भूर्भुवस्सुवरो कटिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋतदामासि सवज्योतिरौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो ऊरुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ब्रह्मज्योतिरसवद्दामा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो जङ्गास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अजो ओस्येकपात् रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो जङ्गास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अहिरसि बुध्नुयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो पादस्थाने रुद्राय नमः त्वगस्तिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेष्वपराजितो भवति ततो भूतप्रेतपिशाचबद्धब्रह्मराक्षसयक्षयमदूतशाकिनी डाकिनी अग्निसर्पस्वापदं शत्रुतस्करज्वराद्युपद्रवजोपघाताः सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु यजमानं रक्षन्तु सकुटुम्बानां रक्षन्तु सर्वान् महाजनान् रक्षन्तु ॐ मनोज्योतिर्षदामाज्यं विच्छिन्नै यज्ञगुं समिमं दधातु या यष्टावससो निमुचश्चताः सन्ददामि हविषाघृतेन गुह्याय नमः अभो ओद्यग्निः समिधा जनानां प्रतिदेनुमिवायति मुषासं यह्वा इव प्रवयामुज्जिहाना प्रवाणवस्य स्रतेनाकमच्चां नाभ्यै नमः अग्निर्मूर्धादिवः ककुत्पतिपृथिव्या अयम् अपागुं रेतागुं च जिन्वतीं हृदयाय नमः मूर्धानन्दिवो अरतिं पृथिव्या वै ईश्वानरमृताय जातमग्निं कविगुं सम्राजमदितिं जनानामासन्नापात्रं जनयन्त देवाः कण्ठाय नमः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्तां पुरोर्वरीयो वरिवस्ते अस्तु जियन्तं त्वा मनुमदन्तु देवाः मुखाय नमः जातवेदा यदि वा पावकोऽसि वैश्वानरो यदि वा वैद्युतोऽसि सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्टिं ददद्यावुर्स्वा शिरसे नमः ब्रह्मा आत्मन् वद सृजतां तदकामयतां समात्मना बध्येति आत्मन्नात्मन्नित्यामन्त्रयतां तस्मै दशमगुं हूत प्रत्यशृणोतु सदशहूतो भवतु दशहूतो हवै नामैषः तं वा एतं दशहूतगुं सन्तं दशहूतेत्याशक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै सप्तमगुं हूत प्रत्यशृणोतु स सप्तहूतो भवतु सप्तहूतो हवै नामैषः तं वा एतगुं सप्तहूतगुं सन्तं सप्तहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयतां
तस्मै षष्ठगुं हूतप्रत्यशृणोतु स षड्ढूतो भवतु षड्ढूतो ह वै नामैषः तं वा एतगुं षड्ढूतगुं सन्तं षड्ढूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन् इत्यामन्त्रयतां तस्मै पञ्चमगुं हूतप्रत्यशृणोतु स पञ्चहूतो भवतु पञ्चहूतो ह वै नामैषः तं वा एतं पञ्चहूतगुं सन्तं पञ्चहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन् इत्यामन्त्रयतां तस्मै चतुर्दगुं हूतप्रत्यशृणोतु स चतुर्हूतो भवतु चतुर्हूतो ह वै नामैषः तं वा एतं चतुर्हूतगुं सन्तं चतुर्हूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः तमब्रवीतु त्वं वै मे नेदिष्टुगुं हूतप्रत्यस्रौषीः त्वयैनानाख्यातार इति तस्मानुहैनागुश्चतुर्हूतार इत्याचक्षते तस्मा आशुश्रूषपुत्रा नागुं हृदयतमः नेदिष्टो हृदयतमः नेदिष्टो ब्रह्मणो भवति य एवं वेद आत्मने नमः येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्त्रायते सप्तहोता तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यः संहितमनुसयन्ति प्राणस्तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्मा आन्यपशो मनीषिनो यज्ञे कृण्वन्ति वदधेषु धीराः यदपूर्वै यक्षमन्तप्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो दशश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरुते किञ्चन कर्म क्रियते तन्मे मनस्सिव सङ्कल्पमस्तु सुसारदिरस्वानिव यन्मनुष्या अन्ये नीयतेभिः इव हृत्प्रतिष्ठं यदजिरञ्जिविष्टं तन्मे मनस्सिव सङ्कल्पमस्तु यस्मिन् ऋचः सामययोगं च यस्मिन् प्रतिष्ठारदनाभाविवाराः यस्मिग्गश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यदत्तषष्ठं त्रिशतगुं सुवीरै यज्ञस्य गुह्यन्नवनाभमाय्यं दश पञ्चत्रिगुं शतै यत्परञ्च तन्मे मनस्सिव सङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तद् सुप्तस्य तदैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येन द्यौ पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषि सञ्चरन्तं तन्मे मनस्सिव सङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यतो अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यतो सूक्ष्मतरं ज्ञेयं तन्मे मनस्सिव सङ्कल्पमस्तु एकादशशतं च सहस्रं चायुतं च नुयुतं च प्रयुतं चाद्भुतं च यद्भुतं च तन्मे मनस्सिव सङ्कल्पमस्तु ये पञ्चदशशतगुं सहस्रमयुतं यद्भुतं च ते अग्निचित्तेष्टकास्तगुं शरीरं तन्मे मनस्सिव सङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनस्सिव सङ्कल्पमस्तु यस्त्यैतं धीरा आपुनन्ति कवयो ब्रह्माणमेतन्त्वा वृणुतुमिन्धुं स्थावरं जङ्गमं द्यौराकाशं तन्मे मनस्सिव सङ्कल्पमस्तु परात् परततं चैव यत्पराश्चैव यत्परं यत्परात् परतो ज्ञेयं तन्मे मनस्सिव सङ्कल्पमस्तु परात् परतरो ब्रह्म तत्परात् परतो हरिः तत्परात् परतो दीशस्तन्मे मनस्सिव सङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुः सामादर्वैश्च तन्मे मनस्सिव सङ्कल्पमस्तु
यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते एह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्जष्टन्दनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरावासं हिमवद्गिरिकन्यकां नीलकण्ठं त्रिनेत्रं च तन्मे मनः शिवसङ्कल्पमस्तु विस्मतश्चक्षुरुत विस्मतो मुखो विस्मतो हस्तवुत विस्मतस्पातु सम्बाहुभ्यां नमति सम्पतत्रैर्द्या वा पृथिवी जनयन् देव एकस्तन्मे मनः शिवसङ्कल्पमस्तु चतुरो वेदानधीयेत सर्वशास्त्रमयं विदुः इतिहासपुराणान् तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोके तनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते तन्मे मनः शिवसङ्कल्पमस्तु मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितम् मानो वधे पितरं मोतमातरं प्रिया मानस्तनुवो रुद्ररीशस्तन्मे मनः शिवसङ्कल्पमस्तु ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनः शिवसङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मीडुष्टमाय तव्यसे ओचेमचन्तमगुं हृदे सर्वो ह्ये श्रुद्धस्तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु ब्रह्मयज्ञानं प्रथमं पुरस्ताद्विषीमतः सुरुचो वेन आवह सबुध्निया उपमा अस्य विष्टाः सतश्च योनिमशतश्च विवस्तन्मे मनः शिवसङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु या आत्मदा बलदा यस्य विश्व उपासते प्रसितयस्य देवाः यस्य छायावृतै यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सुयवोषधीषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु गन्धद्वारान्तरादर्शा नित्यपुष्टाङ्करीषिणीं ईश्वरीघुं सर्वभूतानां तामियोपह्वये श्रियं तन्मे मनः शिवसङ्कल्पमस्तु नमकञ्चमकञ्चैव पुरुषोक्तं च यद्विदुः महादेवं च तत्तुल्यं तन्मे मनः शिवसङ्कल्पमस्तु ययुदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनः शिवसङ्कल्पमस्तु ॐ नमो भगवते रुद्राय शिवसङ्कल्पगुं हृदयाय नमः ॐ सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपातं स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष ये वेदगुं सर्वं यद्भूतै यच्च भव्यम् उतामृतत्वस्येषाणः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्भवदैत्पुरुषः पादोऽस्येहा भवात् पुनः ततो विस्वङ्ग्यक्रामतो शासनानसने अभि तस्माद्विराड जायतां विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वतां वसन्तो अस्यासीदाज्यं ग्रीष्मयध्मस्य रद्दविः सप्तास्यासन् परिदयः त्रिसप्तसमिधकृताः देवायज्ञं तन्वाणाः अबध्नन् पुरुषं पशुं तैयज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायुव्यानो
आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः ऋषः सामानि जज्ञरे छन्दागुं च जज्ञरे तस्मात् यजुस्तस्मादजायतां तस्मादस्वा अजायन्ताम् एके शोभया ततः गावो हजज्ञरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहु कावूरुपादावुच्येते ब्राह्मणो अस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य द्वैस्यः पद्यागुं शूद्रो अजाह्यत चन्द्रमा मनसो जातः चक्षो सूर्यो अजाह्यत मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायत नाभ्य आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्तत पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्नु यदास्ते धाता प्रस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रदिशस्ततस्रः तमेवं विद्वानमृतः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः ओं नमो भगवते रुद्राय पुरुषोक्तकुं शिरसे स्वाहा ओम अद्य सम्भूत पृथिव्यैर्साच्चां विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विददद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतः भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे ततब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे हरेश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिनव्यात्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणाम् ओं नमो भगवते रुद्राय उत्तरनारायणगुं शिखायै वषटो आशुस्यशानो वृषभो न युग्मो घनः क्षोभनर्षर्षणीनां सङ्क्रन्दनो निमिष एकवीरस्य तगुं सेना अजयः साकमिन्द्रः सङ्क्रन्दनेन निमिषेण जुष्णुना युत्कारेण दुश्चवनेन दुष्णुना तदिन्द्रेण जयत सत्सहद्वैयुधो नरहिषु हस्तेन वृष्णा सैषु हस्तैः सरिसङ्गिभिर्वसे सग्गस्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टसिः सोमपा बाहुषद्योर्ध्वधन्वा प्रतिहिता विरस्ता बृहस्पते परिधीयारदेन रक्षोहामित्रागुम् अपबाधमानः प्रपञ्चन् सेना प्रमृणो युधाजयन्नस्माकमेध्यवितारधानां गोत्रभिदं गोविदं वज्रबाहुं जयन्तमज्ञप्रमुणन्तमोजसां इमगुं स जाता अनुवीरयद्वमिन्द्रगुं सकायोऽनुसगुं रबद्धं बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजी सह मानवग्रहाम् अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवितु अभिगोत्राणि सहसा गाहमानो दायो वीरस्य तमन्युरिन्द्रः दुश्चवनपृतनाशालयुध्योऽस्माकगुं सेना अवतु प्रयुस्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञपुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञादित्यानां मरुतागुं स्यद्दवुग्रम् महामनसा भुवनच्चवानां घोषो देवानां जयतामुदस्तात् अस्माकमिन्द्रः समृतेषु द्वसे स्वस्माकय्या इषवस्ता जयन्तु अस्माकं वीरा भवन्त्वस्मानुदेवा अवताहवेषु उद्दर्शयमगवन्नायुधानि सत्त्वनामामकानां महापुंसीम् उद्धृत्रहन् वाजिनान् वाजिनानुद्रदानां जयतामेतु घोषः
उपप्रेतजयता नरस्थिरा वस्सन्तु बाहवः इन्द्रो वस्यर्म यच्चत्वना दृश्या यदा सधा अवसृष्टा परापतशरव्ये ब्रह्म सगुंसिता गच्छा मित्रान् प्रविशमैषान् कञ्चनोच्चसः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जियन्तन्त्वा मनुमदन्तु देवाः यत्र भाणा सम्पतन्ति कुमारा विशिका इव इन्द्रो नस्तत्र वृत्रः विश्वः शर्म यच्छतु असुरान जयन्तद प्रतिरदस्या प्रतिरदत्वं यद प्रतिरदं द्वितीयो होतान्वाह प्रत्येव तेन यजमानो भ्रातृव्यां जयत्यदो अनभिजितमेवाभिजयति दशश्चम्भवतिं दश अक्षरा विराट् विराज्येमौ लोको विद्रुता वनयोर्लोकयोर्विधृत्या अदो दश अक्षरा विराडन्नम् विराट् विराज्येवान्नादे नाद्ये प्रतिष्ठस्य स दिवव अन्तरिक्षमन्तरिक्षमिवाग्निद्रमाग्निद्रे ॐ नमो भगवते रुद्राय आशुश्रुषाणो अप्रतिरधं कवचायहुम् प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तय्यावन्तो गृह्या आस्मस्तेभ्यः कमकरं पशूनागुं शर्मा च शर्म यजमानस शर्म मे यच्चैक एव रुद्रो न द्वितीयाय तस्त आकुस्ते रुद्रपशुस्तञ्जुषस्त्वेषते रुद्रभागः सहस्रस्राम्बिकया तञ्जुजस्व भेषजङ्गभेष्वाय पुरुषाय भेषजमदो अस्मभ्यं भेषजगुं सुभेषजै यदा सती सुगं मेषाय मेष्या अव आम्बरुद्रमदिमह्यवदेवं त्रयम्बकं यदा न श्रेयसकरद्यदानो वशसकरद्यदान पशुमतकरद्यदानो व्यवसाय यातु त्रयम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु येष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतोति ह्यवतदन्वापिनाकहस्तकृत्तिवासाः प्रतिपूरुषमेककपाला निर्वपति जाता एव प्रजा रुद्रा निर्वदयते एकमतिरिक्तं जनिष्यमाना एव प्रजा रुद्रान् निर्वदयते एककपाला भवन्ति एकधैव रुद्रन् निर्वदयते नाभिघारयति यदभिघारयेतु अन्तरवचारुणगुं रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्दिरुद्रस्य भागधेयम् इमान् दिशयन्ति एषा वै रुद्रस्य दिक् स्वायामेव दिशि रुद्रं निर्वदयते रुद्रो वा अपसुकाया आहुत्यै नातिष्ठताम् असौ ते पशुर्दिनिर्दिशेद्यं द्विष्यात् यमेव द्वेष्टि तमस्मै पशुन्निर्दिशति यदि न द्विष्यात् आकुस्ते पशुरुति ब्रूयात् न ग्राम्यान् पशून् हिनस्ति नारण्यान् चतुष्पदे जुहूति एष वा अग्नीनां षड्भिषो नाम अग्निवत्येव जुहूति मध्यमेन पर्णेन जुहूति सृग्वेषाम् अधो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रं निर्वदयते एष ते रुद्रभागः सहस्रस्राम्बिकयेत्याह शरद्वा अस्याम्बिका स्वसां तया वा एष हिनस्तिं यगुं हिनस्तिं तयैवैनगुं सहसमयति भेषजङ्गव इत्याह यावन्त एव ग्राम्याः प्रसवः तेभ्यो भेषजं करोति अव आम्बरुद्रमदिमहीत्याह आशिषमेवैतामास आस्ते त्रयम्बकयजामह इत्याह मृत्योर्मुक्षीयमामृतादिति वा वै तदाह उत्किरन्ते भगस्सलीप्सन्ते मूते कृत्वा सजन्ते यदा जनय्यते वसङ्करोति तादृगेव ततो एष ते रुद्रबाह इत्याह निरवत्यै अप्रतीक्षमायन्ति अपः परिषिञ्चति रुद्रस्यान्तरहित्यै प्रवायेते एस्मान् लोकाच्यवन्ते ये त्रयम्बकैश्चरन्ति आदित्यं चरुं पुनरेत्य निर्वपति यं वा अदितिः अस्यामेव प्रतितिष्ठन्ति ॐ नमो भगवते रुद्राय प्रतिपूरुषं बिभ्राडिति नेत्रत्रयाय वौषट् त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं सिद्धो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि सङ्गयस्त्वं पूषा विदतपाशिनुत्मना आवो राजानमध्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः
अग्निं पुरातनयत्नो रचित्ताद्धिरण्यरूपमवसे कृणुध्वम् अग्निर्होतानि ससादाय जीयानुपस्थे मातुः सुरभावुलोके युपाकविपुरनिष्ठरुता वा धर्ता कृष्णीनामुतमध्ययुद्धः साध्वीमकर्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्यां स आयुराघा आसुरभिर्वसानो भद्रामकर्देवहूतिन्नो अध्याम् अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिहद्विरुदः समञ्झन् सद्यो जज्ञानो विहीमिद्यो अक्यदा रोदसी भानुना भात्यन्तः तिवे वसूनि पूर्वनिकहोतर्दोषावस्तोरेरिरे यज्ञया सह क्षामे विश्वा भुवनानि यस्मिन् सगुं सौभगानि दधिरे पावके तुभ्यन्त अङ्गिरस्तम विश्वा सुक्षितय पृदको अग्ने कामाय ये मिरे अस्यामतङ्कमग्ने तवोत् यस्याम रयुगुं रयुवस्सु वीरम् अस्याम वाजमभिवाजयन्तोऽस्यामद्युम्नमजराझरन्ते श्रेष्ठय्यविष्टभारताग्ने एद्युमन्तमाभराम् वसो पुरस्पृहगुं रयिं सस्वितानस्तन्यतो रोचनस्ता अजरेभिर्नाणदद्भिर्यविष्टः यः पावकः पुरुतमः पुरूणि पृदोनि यज्ञिरनुयाति बर्वन्नो आयुष्टे विश्वतो दधधयमग्निर्भरेण्यः पुनस्ते प्राण आयति परायक्ष्मगुं सुवामिते आयुर्दा अग्ने हविषोषुटानो घृतप्रतीको घृतयो निरेधि घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षिताधिमं तस्मै ते प्रतिहर्यते जातवेदो विशर्षणे अग्ने जनामि सुष्टितिं दिवस्पतिप्रथमं जज्ञे अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सुर्मणा अजस्रमिन्दानयेनञ्जरते स्वाधीः शुचिपावकयोऽग्ने बृहद्विरोचसे त्वं घृतेभिराहुतः दृशानो रुक्मप्रियावद्यौ दुर्दर्शमायुश्रिये रुचाणः अग्निरमृतो अभवद्वयोभिर्यदेनन्द्यौरजनयः सुरेताः आयदिसे नृपतिन्तेज आनुःशुचिरेतो निषक्तं द्यौरभीके अग्निस्यर्दमणवद्ययुवानग्स्वादयन् जनयः सोदयच्च स ते जीयसा मनसा त्वोत उत शिक्षस्वपत्यस्य शिक्षोः अग्ने रायो नृतमस्य प्रभूतौ भूयामते शिष्टुतयश्च वस्वः अग्ने सहन्तमामरद्युम्नः सप्रासहारयिं विश्वायच्चर्षणीरभ्यासा वाजेषु सा सहतु तमग्ने पृतना सहगुं रयुगुं सहस्वाभरां त्वगुं हि सत्यो अद्भुतो दाता वाजस्य गोमतः वक्षान्नाय वशान्नाय सोमपृष्ठाय वेदसे सोमैर्विधेयमाघ्नये वद्माहि सूनो अस्यद्मसद्वा चक्रे अग्निर्जन्साज्यमान्नम् सत्वन्नभोर्जसनवोर्जन्धाराजेवजेर्वृषेक्षेष्यन्तः अग्न आयोगुंसि पवस आसुवोर्जमि सञ्चनः आरे भादस्वदुच्छुणाम् अग्ने पवस्वस्वपा अस्मे वच्चस्सु वीर्यं ददत्पोषगुं रयिं मयीम् अग्ने पावकरोहिता मन्द्रया देवजिह्वया आदेवान् वक्षि यक्षिषाम् सनपावकदीदिवोऽग्ने देवागुम् इहावहाम् उपयज्ञगुं हविश्चनः अग्निः शुचिव्रततमः सुशिर्विप्रः सुशिः कविः शुचिरोचत आहुतः उदग्ने शुचयस्तव शुक्राभ्राजन्त ईरते तव ज्योतिगुष्यच्चयः ॐ त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं सद्धो मारुतं पृक्षयीशिषे त्वं वातैररुणैर्यासि शङ्घयः त्वं पूषा विदतः पाशिनुत्मनां देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीयास्तृतीयेषु श्रयध्वं तृतीयाश्चतुर्देषु श्रयध्वं चतुर्दा पञ्चमेषु श्रयध्वं पञ्चमा षष्ठेषु श्रयध्वं षष्ठा सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वं अष्टमा नवमेषु श्रयध्वं नवमा दशमेषु श्रयध्वं दशमा एकादशेषु श्रयध्वं एकादशा द्वादशेषु श्रयध्वं द्वादशा त्रयोदशेषु श्रयध्वं त्रयोदशा चतुर्दशेषु श्रयध्वं चतुर्दशा पञ्चदशेषु श्रयध्वं
पञ्चदशा षोडशेषु श्रेयध्वं षोडशा सप्तदशेषु श्रेयध्वं सप्तदशा अष्टादशेषु श्रेयध्वं अष्टादशा एकान्नविगुंसेषु श्रेयध्वं एकान्नविगुंसा विगुंसेषु श्रेयध्वं विगुंसा एकविगुंसेषु श्रेयध्वं एकविगुंसा द्वाविगुंसेषु श्रेयध्वं द्वाविगुंसास्त्रयो विगुंसेषु श्रेयध्वं त्रयो विगुंसा चतुर्विगुंसेषु श्रेयध्वं चतुर्विगुंसा पञ्चविगुंसेषु श्रेयध्वं पञ्चविगुंसा षड्विगुंसेषु श्रेयध्वं षड्विगुंसा सप्तविगुंसेषु श्रेयध्वं सप्तविगुंसा अष्टाविगुंसेषु श्रेयध्वं अष्टाविगुंसा एकान्नत्रिगुंसेषु श्रेयध्वं एकान्नत्रिगुंसास्त्रिगुंसेषु श्रेयध्वं त्रिगुंसा एकत्रिगुंसेषु श्रेयध्वं एकत्रिगुंसा द्वात्रिगुंसेषु श्रेयध्वं द्वात्रिगुंसास्त्रयस्त्रिगुंसेषु श्रेयध्वं देवा आस्त्रिरेकादशास्त्रस्त्रयस्त्रिगुंसाः उत्तरे भवताम् उत्तरवर्त्मान उत्तरसत्त्वानः यत्काम इदं जुहोमि तन्मे समृध्यताम् ओयुग्स्यामपतयोरयीणाम् ॐ भूर्भुवस्व स्वाहा ॐ नमो भगवते रुद्राय त्वमग्ने शतरुद्रेयम् इति अस्त्राय पटो ॐ भूर्भुवस्सुवरोमिति दिग्बन्धः ॐ हगुंसः सुशिषद्वसुरन्तरिक्षसद्दोता वेदिसदतिदुर्धुरो न सतो नुसद्वरसदृतसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतो प्रतद्विष्णुस्तवते वीर्यायां मृगो न भीमः कुचरो गिरिष्ठाः यस्योर्षुस्त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वां त्र्यम्बकैयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृता आतु तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वदातमं तुरम्भगस्य धीमहि विष्णुर्योनिं कल्पयतु त्वष्टारूपाणि पिगुंसतु आशिञ्चतु प्रजापतिः धाता गर्भं ददातु ते ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं ध्यामुते मां कस्मै देवाय हविषा विधेमाम् उरसा नमः ॐ यप्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेमाम् शिरसा नमः ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरसो वेन आवहां सबुद्ध्या उपमा अस्य विष्टा सतश्च योनिमसतश्च विवहां दृष्ट्या नमः ॐ महिध्यौ पृथिवी च न यमै यज्ञं मिमिक्षतां पिपृतान्नो भरीमभिः मनसा नमः ॐ उपस्वास्य पृथिवीमुतध्यां पुरुत्रा ते मनुतां विष्टितं जगतु सदुन्दुभे सजोरिन्द्रेण देवैर्दोराद्दवीयो अपसेदशत्रूणो वचसा नमः ॐ अग्नेनय सुपदाराये अस्मान् विश्वानि देववयुनानि विद्वान् योद्युस्मज्जुहुराणमेणो भूयिष्ठान्ते नमवुक्तिं विधेमां पद्भ्या नमः ॐ याते अग्ने रुद्र्यातनोस्तया नः पाहि तस्या आस्ते स्वाहा याते अग्ने यासया रजासया हरासया तनोर्वरिशिष्टा गह्वरेष्टोग्रं वचो अपावदीं त्वेषं वचो अपावदीगुं स्वाहा कराभ्या नमः ॐ यमै यमप्रस्तरमाहि सेदाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्रा आकविशस्तावहं त्वेनाराजन् हविषा मादयस्व कर्णाभ्या नमः उरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां कर्णाभ्यां प्रणामोऽस्ताङ्गमुच्यते ॐ शान्तिः शान्तिः शान्तिः।